ऋणग्रस्तरणान्तु ऋणमुक्तिः कथं भवेत् ब्रह्मवाचः वक्ष्येऽहं सर्वलोकानां हितार्धं हितकामदम् श्रीमदाङ्गारकस्तोत्रमहामन्त्रस्य गौतमऋषिः अनुष्टुप् चन्दः अङ्गारको देवता मम रुण जपे विनियोगः ध्यानम् रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मेष वरदश्च धरासुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानं कृपाकरः धरात्मज भूमो भूमिजो भूमिनन्दनः हङ्गारकोऽयमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणाञ्च जायते तस्य धनम् प्राप्नोत्य संशयम् पुत्र भगवान् भक्तवत्सला नमोऽस्तु ते मामशेष ऋणमाशु विनाशय रक्तगन्धै च च धूपदीपर्गुडोदकैः मङ्गलम् पूजयित्वा तु दीपम् दत्त्वा तदन्तिके ऋणरेकाः प्रकर्तव्या अङ्गरेण तदग्रतः ता ताश्च प्रामार्जयेत्पश्चात् वामपादेन संसृशन् मूलमन्त्रः अङ्गादकमही पुत्रा भगवान् भक्तवत्सला नमोऽस्तु ते माम ऋणमाशु विमोचया एवम् कृते सन्देहो ऋणम् हि त्वधनी भवेत् महतीम् श्रियमाप्नोति धनदो यधा अघ्यम् पुत्रा भगवान् भक्तवत्सला नमोऽस्तु ते माम शेष विमोचया भूमिपुत्र महातेज स्वेदोद्भव नाकिनः రుణర్తస్వాం ప్రపన్నోస్మి గృహానాగ్య నమోస్ ప్రతిరోజు అంగారక స్తోత్ర పారాయణ చేసినవారు విన్నవారు రుణ